परमात्मने नमः। ओम श्री परमात्मने नमः। श्रीमद् भगवत गीता श्रीमद् भगवत गीता अथ प्रथमोऽध्याय। धृतराष्ट्र उवाच धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। किमकुर्वत सञ्जय। सञ्जय उवाच सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् दृष्ट्वा तु पाण्डवानीकम् व्यूढं दुर्योधनस्तदा व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य आचार्यम् उपसंगम्य राजा वचनमब्रवीत् राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् पश्यैतां पाण्डुपुत्राणाम् आचार्यं महतीं चमूम् आचार्यं महतीं चमूम् व्यूढां द्रुपदपुत्रेण व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता तव शिष्येण धीमता अत्र शूरा महेश्वासा अत्र शूरा महेश्वासा भीमार्जुन समायुधि भीमार्जुन समायुधि युयुधानौ विराटश्च युधानो विराटस्य द्रुपदश्च महारथः द्रुपदश्च महारथः दृष्टकेतुश्च किताना दृष्टिकेतुश्च कितानः काशीराजश्च वीर्यवान् काशीराजस्य वीरवान् पुरुजित् कुन्तिभोजस्य पुरीपुण्डिभोजस्य शैव्यश्च नरपुङ्गवः शैलश्च नरपुङ्गवः युधामन्युश्च विक्रान्त युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् पुत्रोऽजाश्च वीरवान् सौभद्रौ द्रौपदेयाश्च सौभद्रो द्रौपदेयाश्च सर्व एव